गुरु अष्टकम् शरीरम् स्वरूपम् यथा वा कलत्रम् यशश्चालुचित्रम् धनम् मेरुतुल्यम् मनश्चेन लग्नम् गुरोरङ्ग्रिपद्मे ततः किम् ततः किम् ततः किम् ततः किम् कलत्रम् धनम् पुत्रपौत्रादि सर्वम् गृहम् बान्धवा सर्वमेतद्विजातम् मनश्चेन लग्नम् गुरोरङ्घ्रिपद्मे ततः किम् ततः किम् ततः किम् ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यम् सुपद्यम् करोति मनश्चेन लग्नम् गुरोरङ्ग्रिपद्मे ततः किम् ततः ता किम् ततः किम् ततः ता किम् ता ता विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचार वृत्तेषु मत्तो न चान्यः मनश्चेन लग्नम् गुरोरङ्िपद्मे ततः किम् ततः किम् ततः किम् ततः किम् क्षमामण्डले भूप भोपालवृन्दैः सदा सेवितम् यस्य पादारविन्दम् मनश्चेन लग्नम् गुरोरङ्घ्रिपद्मे ततः किम् ततः किम् ततः किम् ततः किम् यशो मे गतम् दिक्षु दान जगद्वस्तु सर्वम् करे यत्प्रसादात् मनश्चेन लग्नम् गुरोरङ्घ्रिपद्मे ततः किम् ततः किम् ततः किम् ततः किम् न भोगेन योगेन वाजिराजौ न कान्ता मुखेनैव वित्तेषु चित्तम् मनश्चेन लग्नम् गुरोरङ्घ्रिपद्मे ततः किम् ततः किम् ततः किम् ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनोवर्तते मे त्वनर्घ्ये मनश्चेन लग्नम् गुरोरङ्घ्रिपद्मे ततः किम् ततः किम् ततः किम् ततः किम् गुरोरष्टकम् यः पठेत् पुण्यतेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाञ्छितार्थम् पदम् ब्रह्म सन्न्यम् गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरोरुक्तवाक्ये मनो यस्य लग्नम्